अथ श्रीमन्नारायणीयं षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च तक्षोभिरिञ्च तनयोदमनस्तदु मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषुत्वतां च स्वाहां हविर्बुधिसदीं गिरिशेद्रदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावम् यज्ञन्मणिप्रमुदिताः क्रतुतूर्यकोशाः पुष्पोत्तरान् प्रववर्षूर्नुनुसृप्रौकाः दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपःसमराभिलव्यैः पर्यायुनिर्मिततपःसमरौ भवन्तौ शिष्टैककङ्कटममुं यहतां सलीलम् अन्वाचरन्नुपतिशन्नपि मोक्षधर्मं प्रातृमान् प्रमद्यवाप्सीः शक्रोधते तमशबोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिकायमारम् कामो वसन्तमलया निलबन्तुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वाम् पीतस्य वात जगति मृदुहासभाजा भीत्यालमङ्गज वसन्त सुराङ्गनावः मन्मानसं त्रिगजदुत्पमुदिप्रुवाणः त्वं विस्मयेन परिदस्तु नाम दक्षां प्रादर्शयस्व परिचारकादराक्षीः सम्मोहनाय मिलिता मदनातयस्ते दत्तासिका परिमलैः किल मोहमापुः तत्तां त्वया च जगृहुस्त्रपयैव सर्वासि गर्वशमनं पुरुरुर्वशीं तां दृष्ट्वोर्वशीं तव गदां च निशम्य शक्रः पर्याकुलो जनि भवन्महिमाममर्ष्यात् एवं प्रशान्तरमणीयतरावतारात् सत्तोतिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलानया रजोऽन्तः नात्यारुदस्तस्वयि कष्टमशान्तिरासीत् येन व्यरन्तसभवत्तनुमेव शर्वम् यज्ञे च वैरपिशुने ससुधाव्यमासीन् कृत्ते समर्थितमकः सतुकृतशीर्षः देवप्रसादितहरा ततलब्धजीवः सत्पूरितः सतुवरः पुनरापशान्तिम् सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तम् नारायण अखिल गुरो भगवन्नमस्ते नारायण अखिल गुरो भगवन्नमस्ते इति श्रीमन्नारायणीयं सप्तदशं दशकं ध्रुवचरितवर्णनम् उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्यासु नुदिरितिभक्तुरनादृशा सा स्वामेव नित्यमगति शरणं कथाभूत् अङ्गे पुदुसुरचिपुत्रकममुत्तमन्तम् दृष्ट्वा ध्रुवः किल सुनीतिसुतोतिरोक्ष्यन् आचिक्षिपे शिरसुशिस्तुतरां सुरुच्या दुःसंयजा खलु भवद्विमुखैरसूया द्वन्मोहिते पितरि पश्यति धारवश्ये दूरं दुरुक्ति निहितस्तकतो निजाम्बाम् साभिस्तकर्मति संसरणाय पुंसाम्
त्वत्पादमेव शरणं शिशिवे शशंस आकर्ण्य सोऽपि भवदर्शन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्तुष्ट नारद निवेदित मन्त्रमार्गः स्वामाररात तपसा मधुगाननां ते तातो विषण्ण हृदये नगरीं तदेन श्रीनारदेन परिशान्तितचित्तवृत्तौ बालस्वदर्पितममाक्रमवर्तितेन निन्ये कठोर तपसा किल पञ्चमासान् तावत् तपोबलनिःश्वसितेति कन्ते देवातिदस्त्वं मुदयत् करुणात्रचेताः तत्रूपचित्रसनलील नमते पुरस्तात् आविर्बभूवित विभो गरुडाधिरूढः दत्तर्शन प्रमद पराङ्गितं तं तृप्त्यां निमग्नमिव रूपरसायने ते दुष्टु समानमवगम्य कपोलदेशे संसृष्टनवासितरेण तथा तरेण तावत् विपोत विमलं प्रणुवन्तमेनम् आभाषदास्त्वम् अमकं यदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपादौ विनिवृत्तिहीनम् इत्युचिचित्रैकते निरुपन्ननोऽसौ आनन्दिता किल जनो नगरीमुपेतः प्रेमे चिरं भवतनुग्रहपूर्णकामः साते कदेव वनमातृतराज्यभारः यक्षेण देव निगते पुनरुत्तमेऽस्मिन् यक्षैः स युक्तनिरतो विरतो मनुज्ञा शान्त्या प्रसन्न हृदया ददनानुभेदान् दत्भक्तिमेव सुदृढा मौरुणोत्महात्मा इति श्रीमन्नारायणीये श्रीध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ श्रीमन्नारायणीयम् अष्टादशं दशकं पृथुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतस्तेन नामा दत्तोष व्यजितमसस्राजवर्यः तत्पादे निहितमनावनं कतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौरात्यैरूपनियतः कठोरवीर्यः सर्वेभ्यो निजफलमेव सम्प्रशंसन् पूचक्रे तव यजनान्ययञ्जरौषीत् सम्प्राप्ते हितकथनाय तापसौगे मद्धोऽन्ये भुवनपतिर्न कश्चनेति दन्निन्तावचनपरो मुनीश्वरैस्तैः शाभाग्नौ शलपदशामनायिवेनः तन्नासात् कलज वीरुगैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते ददङ्गे जक्ताके परिमदिता दोरुदण्डाः तोर्दण्डे परिमदिते द्वमाविरासीः विज्ञातः पृथिरिति तापसोपदिष्टैः सुधात्यैः परिणतभाविभूरिवीर्यः मेनाद्या कफलितसम्पदन्तरित्रीम् आक्रान्तं निजधनुषा समामकार्षीः भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नान्तीन्यभिलक्षितानि यानि तानि सच्चन्तं सुरभिधनु मधुहस्त्वम् आत्मानं यजति मकैः सयीत्रितामन् आरप्ते शततमवादिवेतयागे स्वत्तालुशतमकयेत्यनीचवेषः कृत्वा स्वन्तवदनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वादिनं हरन्तम् वह्नौ मुनिवरमण्डले जुहूषौ वृन्ताने कमलभवे कृतो समाप्तौ
साक्षात् त्वामधिरिपुमयि सदा स्वयं स्वम् दत्तद्वरममुलुप्य भक्तिमेकां कङ्कान्ते विहितपदः कदापि देव तत्रस्थं मुनिनिवहं हितानि शंसन् ऐशिष्टासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं ददानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तापृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातकेकवासिन् इति श्रीमन्नारायणीये भृगुचरितवर्णनं नाम अष्टादशं दशकं समाप्तम् नारायण अखिल गुरो भगवन् नमस्ते नारायण अखिल गुरो भगवन् नमस्ते अथ श्रीमन्नारायणीयम् एकोनविंशं दशकं प्राचेतसकथानुगुणम् पृतोस्तु नप्ता पृथुधर्मकर्मतः प्राचीन युवतौ सदश्रुतौ प्राचेतसो नाम सुते संस्कृतान् अजीजनन् करुणाङ्कुरानिव विदुशुश्रूषा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते वयोनिधिं पश्चिममेत्य तत्तडे सरोवरं सन्तत्रिशूर्मनोहरम् तथा भवतीर्थमितं समागतः भवो भवत्सेव दर्शनात्रुतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपाधिसत्कभक्ततमस्तवस्तवम् स्तवं जपन्तस्तममी जलान्तरे भवन्तमाशे विशतायुतं समाः भवत्सुखास्वादरसातमीश्रियान् बभूव कालो ध्रुववन्न शीघ्रता तभोऽपि रेषामधिमात्रवर्तिभिः प्रयत्नहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारत प्रदर्शितात्मा भवतात्मताययौ कृपाफलेनैव पुरः प्रचेतसा प्रकाशमाकाः पदकेन्द्रवाहनः विराजिचक्रातिवरायुधांशुभिः जाभिरष्टाभिरुददंशतिः प्रचेतसां तवोदयाचदामपि तमेव कारुण्यभराध्वराननाथाः भवद्भि चिन्तापि शिवाय देहिनाम् भवत्वसौ रुद्रनुदिश्च कामदा अवाप्य कान्तान् तनयामकीरुहां तया रमस्वन् दशलक्षवत्सरी सुदोस्तु दक्षो ननुदक्षनाच्च मां प्रयास्य देदी न्यगतो मुदैव तान् ततश्च देबुलदलरोदिनस्तरून् कृता दहन्तो दृहिणेन वारिताः त्रिमैश्च दत्तान् धनयामवाप्यताम् तदुक्तकालं सुखिनो गिरेमिरे अवाप्य दक्षं च सुदङ्कृतात्पराः प्रचेतसो नारदलब्धया धिया अवापुरानन्तपदन्तताविदः समीशवातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम दशकं समाप्तं नारायण अखिल गुरो भगवन् नमस्ते नारायण अखिल गुरो भगवन् नमस्ते